हरिः ओम्। ईशानस्सर्वविद्यानाम् ईश्वरस्सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम्। परमादरणीयाः सभाध्यक्षाः स्वामिपादाः, तत्र मूलस्वरूपम् अथवा बीजव्याख्यानम् उपस्थापयितुं समादृताः वाराणसीतः विद्वांसः प्रोफेसर् राजाराम शुक्लमहोदयः, एवं कालटि विश्वविद्यालयस्य कुलपतयः धर्मराजन् महोदयः, एवं सुन्दर मुक्तेश राव महोदयः, एवं सुन्दरमहोदयाः। विशेषतः अधुना सर्वस्य कार्यक्रमस्य आयोजनं कुर्वत्यः गौरी माहुल्कर् महोदयाः, एवम् अग्रे उपस्थिताः सर्वे विद्वांसः बान्धवाः। एकं प्रथमतः केवलं निमेषद्वयं, यतोहि चिन्मयस्वामिपादानां चिन्मयसंस्थायाः स्मरणदृष्ट्या उपस्थाप्य तदनन्तरम् अग्रे सरामि। तत्र महतां हि सर्वमथवा जनातिगम्, महतां हि सर्वम् अथवा जनातिगम्। सामान्यतः द वर्क्स् आफ् ग्रेट् मेन् आर् एक्स्ट्राडिनरी। कारणं चिन्मयस्वामिनां तदनन्तरं ये आगताः अधुनापि समुपस्थिताः, तेषां कार्यं तादृशं भवति समग्रे समाजे किमपि विशिष्टं स्थापयितुं तेषां कार्यं भवति। प्रत्येकमपि कार्यं जनातिगम् एक्स्ट्राडिनरी एव प्रायशः तिष्ठति इति मम भावना अस्ति। पुनः एतैः चिन्मयानन्दस्वामिपादानां व्याख्यानमध्ये अपि भवति स्म, तेषाम् अप्यप्रसिद्धं यशसैः पुंसाम् अनन्यसाधारणमेव कर्म। सामान्यमपि कार्यं स्यात्, यदि प्रारम्भे किमपि नूतनं प्रारब्धुम् अप्रसिद्धं प्रसिद्धं भवेदिति नास्ति, समाजे सामान्यं नूतनं कार्यं कर्तुं प्रायशः एतेषां प्रयत्नः। एवं चिन्मयविश्वविद्यालयस्य पूर्वं यदा कुलपतयः आसन् महादेवन्महोदयाः, अधुना एतैः तादृशं कार्यं प्रारब्धमासीत्। अतः एतदेकं वैशिष्ट्यं भजते। अतः चिन्मयसंस्थायाः स्मरणं कृत्वा अहम् अग्रे सरामि। अत्र विषयाणां मध्ये यतोहि पूर्व एवं प्राचीन अर्वाचीनशास्त्रस्य समन्वयं कर्तुं केचन विषयाः स्थापिताः उपोद्घातमध्येपि तैरुक्तमासीत्, कथं शास्त्राणाम् आधुनिकसन्दर्भे उपयोगित्वं पुनः तेषां परिष्कारः अथवा तत्र प्रावीण्यं परस्परसम्बन्धः स्थापयितुम् इयं गोष्ठी सार्थकसंवादः प्रवर्तते इति। एकं शास्त्रविज्ञानयोर्मध्ये यदा विचारः आयाते तदानीं योनूचानः सनो महान्, प्रायशः एतद्ध्येयवाक्यमपि अस्ति अस्मत् संस्थायाः। अनूचानः कः इति निरूपणावसरे ऋषीणां निधिगोपः इति अनूचानः, अनूचानः नाम ऋषीणां निधिगोपः, ये क्रान्तदर्शिनः ऋषयस्सन्ति तेषां निधिः कः इति चेत् वेदः। वेदो नाम ज्ञानं, केवलं मन्त्रोच्चारणमित्यादिकमेव नास्ति, तत् प्रधानं। यतोहि उच्चारणं बाह्यं स्वरूपं विना तस्य प्रकाशः न भवेत्, किन्तु तेषां वेद एव भारतीयानां क्रान्तदर्शिनां ऋषीणां या सम्पदस्ति अस्माकं सम्पद्वर्तते, तस्य संरक्षणमेव प्रधानम्। यः तद्रक्षति निधिगोपः,
स एव अनूचानः। अतः एतस्मिन् अर्थे वयम् अनूचानाः। पुनः भारतीयपरम्परा एवं भवति, वेदस्य यथार्थज्ञानस्य संरक्षणार्थं शास्त्राणि प्रवृत्तानि, अत एव वेदाङ्गानि। शास्त्रमेव विज्ञानं, प्रत्येकस्मिन् शास्त्रे प्रत्येकः ऋषिः शास्त्रज्ञः सोपि महर्षिरेव, सः नूतनं विविधम् अपि च वास्तवं वेदनिष्ठं ज्ञानं युक्त्या अथवा आधारेण क्वचित् प्रयोगेण साधयति। अत एव शास्त्रं वेदनिष्ठज्ञानस्य संरक्षणाय प्रभवति, तदेव शास्त्राणां संरक्षणं। तर्हि केवलम् अस्माकम् उपरि आक्षेपः भवति शास्त्राणां रटनं, शास्त्रे एवमस्ति, अस्मत्परम्परायामेवमस्ति इति केवलं प्रशंसया सर्वं सिद्ध्यति इति नास्ति। प्रयोगेन तस्य तत्र यन्निहितं ज्ञानं तस्य साक्षात् प्रयोगं कृत्वा प्रदर्श्य शोधकार्यम् आवश्यकं। तादृशं कार्यं कर्तुम् एतादृशाः संस्थाः प्रवर्तन्ते। तत्र अधुना कथं शास्त्रपरम्परायाः एवं शास्त्रस्य संरक्षणं भवेदिति प्राचीनविद्यानिष्णाताः एवम् आधुनिकदृष्ट्यपि येषां सविधे अस्ति तेषां कीनोट् अड्रेस् मध्ये भवेदिति मन्ये, अतः तत् स्पष्टुं नेच्छामि। तथापि कथमेतद् भवितुमर्हति? सूरयो विश्वा आशास्तरीषिणी तरीषणि, एवं मध्ये वैदिकप्रयोगमध्ये भेदः न भवेत्। अस्माकं संस्कारवशात् नाम लौकिकसंस्कृतकारणात् क्वचित् भेदः भवति, तन्न भवेत्, अतः तरीषणि। नाम एतत् सर्वं ज्ञानिभिः, ये तज्ञाः सन्ति, इण्टलेक्चुयल्स्, एवं नास्ति ज्ञानिनो नाम केवलं पण्डितः नाम वस्त्रादिकं धृत्वा सः आगच्छति स एव पण्डितः इति नास्ति। बाह्यवेशभूषादिकं विना आन्तरिकं ज्ञानं, तादृशं सत्त्वं यत्र वर्तते, ते सर्वे ज्ञानिनः, तेषाम् असाध्यं नास्ति। विशेषतः भारतीयज्ञानिनाम् असाध्यं किमपि नास्ति। पश्यन्तु एते तपस्विनः किं किं न कुर्वन्ति, किं किं न साधयन्ति। अतः अधुनापि कलियुगेपि अथवा अस्मिन् कालेपि भारते तपस्विनस्सन्ति, कर्मभूमौ प्रतिदिनं तपस्विनः तपस्विनां जनिर्जायते इति मम विश्वासः। अन्यथा अस्मादृशानां जीवनं कथं भवेत्? वयं पराक्रमेण स्मः, किन्तु सामान्यतः एतत् सर्वम् एतादृशैः तपस्विरेव पाल्यते। अत एव तत्र सूरयो विश्वा आशास्तरीषिणि, ऋग्वेदस्य ऋग्वर्तते, एते ज्ञानिनः, सर्वं कर्तुं शक्नुवन्ति, सर्वा आशाः नाम ज्ञानी लोग सब दिशाओं को पार करने में समर्थ होते हैं, विश्वस्मिन् विश्वे विविध रूपेण। अतः एतादृशी भवतु अस्माकं संकल्पः। उत्सर्पिणी खलु महतां प्रार्थना सर्वदा, यतोहि कालिदासस्य वचः उत्सर्पिणी खलु महतां प्रार्थना, यदा ते निरूपयन्ति तदानीं तेषां मनसि तादृशी भावना वर्तते येन सर्वतोमुखविकासः सम्भवेत्। किन्तु एकं सत्यम्, अस्माभिः ये अध्येतारः एवं वयमपि छात्राः स्मः, तत्र सर्वदा मया एतद् स्मर्यते, न ऋते शान्तस्य सख्याय देवाः, ऋग्वेदस्य विवचः, न ऋते श्रान्तस्य, श्रान्तो नाम परिश्रमः, शान्तिः, परिश्रमं विना प्रयत्नं विना देवाः अपि नेच्छन्ति। देयर् लव् इस् रिजिस्टर्ड् टुवर्ड्स् द हार्ड् वर्कर्, गाड्स् लव् अथवा गाड्स् ब्लेसिङ्ग्स्। यदि परिश्रमः भवति, सङ्कल्पः भवति, साहसेन अग्रे सरामः, नूतनं नूतनम् आविष्कारं कर्तुं प्रभवामः, तदानीमेव देवाः अपि सहकुर्वन्ति, अन्यथा कथं सहकुर्युः। अतः तादृशप्रयत्नेन वयमग्रे सरामः। एवम् इयं गोष्ठी नूतन आयामान् उद्घाट्य भारतीयपरम्परां रक्षतु। सर्वदा मया
पूर्वमपि अहम् आगच्छामि स्म. अधुना यदा आदिशङ्कराचार्याणां जन्मभूमिं प्रति आगच्छामि तदानीम् एतदेव स्मर्यते सर्वदा बहुवारं. यथा वृक्षस्य सम्पुष्पितस्य दूराद् गन्धो वात्येवं पुण्यस्य कर्मणो दूराद् गन्धो वाति. सम्पुष्पितस्य वृक्षस्य सुगन्धरूपेण आकर्षिताः भवन्ति. तादृशं तादृशसुगन्धो नाम आध्यात्मिकसुगन्धः, एवं मानसिकशान्तिं प्राप्तुं भवन्ति तादृशस्थानम्. इतः तादृशं साहसं कर्तुं वयं सर्वे प्रभवामः. तदर्थं भगवते अनुगृह्णातु, शिवः अनुगृह्णातु, एवं तपस्विनां ऋषीणामपि अनुग्रहः अस्माकम् उपरि भवतु. शन्नः पुरन्धीः शमसन्तु रायः. अस्माकं बुद्धिशक्तिः, अस्माकम् ऐश्वर्यं सम्पूर्णविश्वस्य शान्त्यर्थम् उद्धाराय कल्याणाय भवेदिति आशासे सर्वमङ्गलं कामे इति उक्त्वा सङ्गोष्ठीसत्रस्य उद्घाटनं घोषयामि. धन्यवादः.